स्वधेनुर्जातं बलवीर्यवर्धनं दिव्यामृतान्तं तरसंप्रदंशितं श्रीचण्डिके दुग्धसमुद्रसम्भवे गृहाणदुग्धं मनसा मया दुग्धस्नानान्ते आचमनीयं जलं समर्पयामि। दधिस्नानं ओम तदिक्रापणो आकारिकं जिष्णोरसवाजिनः सुरभिनो मुखाकर्पण आयुगो गितारिकद क्षीरोभवं स्वादसुधामयं च श्रीचन्द्रकान्ते सदृशं सुलोभना श्रीचण्डिके शुम्भनिशुम्भनाशिनी स्नानार्थमङ्गीकुरुते पितं दधे। भूर्भुवस्व त्रिगुणात्मिकायै महाकाली महालक्ष्मी महासरस्वती नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते आचमनीयं जलं समर्पयामि। घृतस्नानम् ओम घृतं विविक्षे घृतमशयो निघृते स्थितो घृतं वस्यताम अनुपदमापहामादय स्वाहा घृतं प्रियावक्षीयभ्यं क्षीरजोद्भूतमिदं मनोज्ञं प्रतिपन्नीतुतिपावितं च श्रीचण्डिके दत्यविनाशदक्षे हेयं कवीनं परिगृह्यतां च। भूर्भुवस्व त्रिगुणात्मिकाय महाकाली महालक्ष्मी महासरस्वती नमः। कृतस्नानान्ते आचमनीयं जलं मधुस्नानम् ओम मधुपादार्यताय ते मरुचरन्ति सिन्धवः माध्वीर्नः सन्तोकदे मधुरकमुदोकशो मधुमत्पार्थिवगो रजः मधुद्यवोरस्तुनः पिता मधुमानो वनस्पतिर्मधुमास्तु सूर्या माध्वीर्गावो भवन्तु नः माधुर्यमिश्रं मधुमक्षिकागणै वृक्षालिरम्यैर्मधुकानिनेचितं श्रीचण्डिके शङ्कर प्राणवल्लभे स्नानार्थमङ्गे गुरुतेर्पितं मधु मधुस्नानान्ते आचमनीयं जलं समर्पयामि। शर्करास्नानम् ॐ अपागुणरसमुद्वयशगुं सूर्ये शन्तगुं समाहितम् अपागुरससंयोरसस्तम्भो गृह्णाप्युत्तममुपयामि गृहीतोऽसीन्द्राय त्वाजुष्टं गृह्णामि एकदेयो योनिनिन्द्राय त्वाजुष्टतमम् पूर्णेक्षुकाम्योदि समुद्भवम् इमां माणिक्यमुक्ता फलदाम मञ्जुलां श्रीचण्डिके चण्डविनाशकारिणी स्नानार्थमङ्गी गुरुसर्गरां सुमान्। भूर्भुवस्व त्रिगुणात्मिकायै महाकाल्यै महालक्ष्मी महासरस्वत्यै नमः। सर्गरास्नानं समर्पयामि। पञ्चामृतस्नानम् ॐ पञ्चनद्यः सरस्वते मभयन्त सरोदसः सरस्वते तु पञ्चदासो देशे भवसरिता पयोदधिकृतं चैव मधुजो सर्गरायुधं पञ्चामृतमयारीतं स्नानार्थं प्रतिगृह्यताम्। त्रिगुणात्मिकायै महाकाल्यै महालक्ष्मी महासरस्वत्यै नमः। पंचामृतस्नानान्ते तीर्थोदकस्नानम् सुगंधित द्रव्य है चलिए एतच्चम्पकतैल अम्ब विविधैर्पुष्पैर्मुहुर्भासितं न्यस्तं रत्नमये सुवर्णचषके भृङ्गैर्भ्रमद्भिर्भ्रमन् सानन्दं रजसुन्दरेभिरभितो हस्तैर्कृतं चिन्मये केजेषु भ्रमरप्रभेषु सकलं शृङ्गेषु च लिप्यताम्। मातः कुङ्कुमपङ्कनिर्मितिविदं देहे तपोद्वर्धनं भक्त्याहं कलयामि हेमरजसा सम्मिश्रितं केशरैः केशानामलकैर्विशोध्य विशदान् कस्तूरिकाद्यञ्चितैः स्नानं ते नवरत्नकुम्भभिर्दा सम्भाषितोष्णोदकैः। तीर्थोदकस्नानं शुद्धजलेन स्नानम् एलासीरसुभाषितैषु कुसुमैर्गङ्गादितीर्थोदकैः माणिक्यादिकमौक्तिकामृतयुतैः स्वच्छैः सुवर्णोदकैः मन्त्रान्वैदिकतान्त्रिकान् परिपठन् सानन्दमत्यादरात् स्नानं ते परिकल्पयामि जननी स्नेहात्मङ्गे कुरु। महाभिषेकस्नानम् ओम हिरण्यवर्णामरुणीं सुवर्णारजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषाणः अश्वपूर्वां नतमध्याम् अस्तिनादप्रबोधिनीं श्रियं देवीमुपह्यवय श्रीर्मा देवीर्जुषतां कांसोस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेहोपमहे श्रियां
चन्द्रां प्रभासां विष्णाचलन्ते श्रियं लोके देवजुष्टां मदारां तां पद्मनेमिं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां वाम्रणे आदित्यवर्णे तपसोति जातो वनस्पतिस्तौ रक्षोदबिल्वः तस्य फलानि तपसानुदन्तो माह्यान्तरायास्य बाह्या अलक्ष्मीः उपेतु मां देवसखा कीर्तिश्चावणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं प्रतिददातु मे चोत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वान् निरुदमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपमये श्रियं मनसा काममागोदं वाचा सत्यमशीमहे पशूनां रूपमन्यस्य मयि श्रीः श्वेतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि जगले तव समयगृहे निजदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्राभिरणमयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मानमिन्द्रियं पुरुषाणः या शुचिप्रियतो भूत्वा जुह्यादात्मन्वहम् सूक्तं पञ्चदशर्जं च श्रीकामसततं जपे ॐ श्रीश्चदे लक्ष्मी शवत्न्यां अहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनो व्यातं इषुणन्निखाणमं मयि खाण सर्वलोकं मयि खाण भूर्भुवस्वत्रिगुणात्मकाय महाकाली महालक्ष्मी महासरस्वत्यै नमः महाभिषेकस्नानं समर्पयामि जातं शुद्धो